श्रीमद्भागवत महापुराणं प्रथमस्कन्धः अथ अष्टमोऽध्यायः। परीक्षिते कातलं कुन्तीं तुतियम्। सूत उवाच अथ ते सम्परेतानां स्वानामुदगमिच्छतां दातुं सकृष्णा गङ्गायां पुरस्कृत्य ययुस्त्रियः ते नियोदकं सर्वे विलप्य च भृशं पुनः आप्लुता हरिपादाब्जरजः पूतसरिज्जले तत्रासीनं गुरुपतिं धृतराष्ट्रं सहानुजं गान्धारीं पुत्रशोकार्तां पृतां कृष्णां च माधवः सान्त्वयामास मुनिभिर्हतबन्धूंश्चार्पिता भूतेषु कालस्य गतिं दर्शयन्न प्रतिक्रियां साधयित्वा जातशत्रो स्वं राज्यङ्कितवैर्हृतं घातयित्वा सतो राज्ञः कचस्पर्शक्षतायुषः त्रिभिरुत्थमकल्पकैः तद्यशः पावनं दिक्षु शतमन्योरिवातनोत् आमन्त्र्य पाण्डुपुत्रांश्च शैनीयोद्धवसंयुतः द्वैपायनादिभिर्विप्रैः पूजितैः प्रतिपूजितः गन्तुं कृतमतिर्ब्रह्मन् द्वारकां रथमास्थितः उपलेभेऽभिधावन्तीम् उत्तरां भयविह्वलाम् उत्तरोवाच पाहि पाहि महायोगिन् देवदेव जगत्पते नान्यं त्वदभयं पश्ये यत्र मृत्युः परस्परम् अभित्रवति मामीश शरस्तप्तायसो विभो कामं दहतु मां नाथ मामे गर्भो निपात्यताम्। सूत उवाच उपधार्य वचस्तस्या भगवान् भक्तवत्सलः अपाण्डवमिदं कर्तुं द्रोणेरस्त्रमबुध्यत तर्ह्येवाथ मुनिश्रेष्ठ पाण्डवाः पञ्चसायकान् आत्मनोऽभिमुखान् दीप्तान् आलक्ष्यास्त्राण्युपादतुः व्यसनं वीक्ष्य तत्तेषाम् अनन्यविषयात्मनां सुदर्शनेन स्वास्त्रेण स्वानां रक्षां व्यधात् विभुः अन्तस्थः सर्वभूतानाम् आत्मा योगेश्वरो हरिः स्वमायया वृणोद्गर्भं वैराट्याः कुरुतन्तवे यद्यप्यस्त्रं ब्रह्मशिरस्त्वमोघं चाप्रतिक्रियं वैष्णवं तेज आसाद्य समशां यद्बृहूद्वः मामं स्थाह्येतताश्चर्यं सर्वाश्चर्यमयेच्युते य इदं मायया देव्या सृजत्यवति हन्त्यजः ब्रह्मतेजो विनिर्मुक्तैः आत्मजैः सह कृष्णया प्रयाणाभिमुखं कृष्णम् इदमाह पृथा सती। कुन्त्युवाच नमस्ये पुरुषं त्वाद्यम् ईश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानाम् अन्तर्बहिरवस्थितं मायाजवनिकाच्छन्नम् अज्ञाधोक्षजमव्ययं न लक्ष्यसे मूढदृशा नटो नाट्यध्रो यथा तथा परमहंसानां मुनीनाम् अमलात्मनां भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः।
नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये यथा ऋषिकेशखलेन देवकी कंसेन रुद्धादिचिरं शुचार्पिता विमोचिताहं च सहात्मजा विभो त्वयैव नातेन मुहुर्विबद्गणात् विशान्महाग्नेः पुरुषाददर्शनात् असत्सभाया वनवासकृच्छ्रतः मृधेनेकमहारथास्त्रतो द्रौण्यस्त्रतश्चाश्म हरेभिरक्षिताः विपदः सन्तु नः शश्वत् तत्र जगद्गुरो भवतो दर्शनं यत् स्यात् अपुनर्भवदर्शनं जन्मैश्वर्यश्रुतश्रीभिरेदमानं मदः पुमान् नैवार्हत्यभिधातुं वै त्वामकिञ्चन गोचरं नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपतये नमः मन्ये त्वां कालमीशानम् अनादिनिधनं विभुं समं चरन्तं सर्वत्र भूतानां यन्मितः कलिः न वेद कश्चिद् भगवंश्चिकीर्षितं तवेहमानस्य नृणां विडम्बनं न यस्य कश्चिद्दयितोऽस्ति कर्हि चेत् द्वेष्यश्च यस्मिन् विषमामतिर्नृणां जन्म कर्म च विश्वात्मन् अजस्या कर्तुरात्मनः तिर्यं ऋषीषु यादस्सु तदत्यन्तविडम्बनम् गोप्या दते त्वयि कृतागसितामतावत् या ते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षं वक्त्रं निनीय भयभावनया स्थितस्य सा मां विमोहयति भीरपि यद्बिभेति केचिदाहुरजं जातं पुण्यश्लोकस्य कीर्तये यदोः प्रियस्यान्भवाये मलयस्येव चन्दनम् अपरे वसुदेवस्य देवक्यां याचितोऽभ्यगात् अजस्त्वमस्य क्षेमाय वधाय च सुरद्विषां भारावतारणायान्ये भुवो नावैवो ददौ सीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्थितः भवेस्मिन् क्लिश्यमानानाम् अविद्याकामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन शृण्वन्ति गायन्ति गृह्णन्त्यभीक्ष्णशः स्मरन्ति नन्दन्ति तवेहितं जनाः ता एव पश्यन्त्यचिरेण तावकं भवप्रवाहो परमं पदाम्बुजम् अप्यद्यनस्त्वं स्वकृते हितप्रभो जिहाससि स्वित्सुहृदोऽनुजीविनः येषां न चान्यद्भवतः पदाम्बुजात् परायणं राजसुयोजितां हसाम् केवयं नाम रूपाभ्यां यदुभिः सह पाण्डवाः भवतो दर्शनं यर्हि ऋषिकानामिवेशितुः नेयं शोभिष्यते तत्र यतेदानीं गदाधर त्वत्पदैरङ्गिता भाति स्वलक्षणविलक्षितैः इमे जनपदा स्वृद्धाः सुपक्वौषधिविरुधः वनाद्रिनद्युतन्बन्धो ह्येधन्ते तव वीक्षितैः अत विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं चिन्धि दृढं पाण्डुषु वृष्णिषु त्वयि मेऽनन्यविषया मतिर्मधुपते सकृत्
रतिमुद्वहता दद्धा गङ्गेवौ गमुदन्वति श्रीकृष्ण कृष्ण शकवृष्ण्यऋषभावनिदृक् राजन्यवंशदहनानपवर्गवीर्य गोविन्द गोद्विजसुरार्तिहरावतार योगेश्वराखिलगुरो भगवन्नमस्ते। सूत उवाच पृथयेतं कलपदैः परिणूताखिलोदयः मन्दं जहास वैकुण्ठो मोहयन्निव मायया तां पाडमित्युपामन्त्र्य प्रविश्य गजसाह्वयं त्रियश्च स्वपुरं यास्यन् प्रेम्णा राज्ञा निवारितः व्यासाद्यैरीश्वरेहाज्ञैः कृष्णेनाद्भुतकर्मणा प्रबोधितोऽपीतिहासैर्नाबुध्यत सुचार्पितः आह राजा धर्मसुतश्चिन्तयन् सुहृदां वधं प्राकृतेनात्मना विप्राः स्नेहमोहवशं गतः अहो मे पश्यताज्ञानं हृदि रूढं दुरात्मनः पारक्यस्यैव देहस्य बह्व्यो मे क्षौहिणीर्हताः बालद्विजसुहृन्मित्रपितृभ्रातृगुरुद्रुहः न मे स्यान्निरयान्मोक्षो ह्यपि वर्षायुतायुतैः नैनो राज्ञः प्रजाभर्तुः धर्मयुद्धे वधोद्विषाम् इति मे न तु बोधाय कल्पते शासनं वचः स्त्रीणां मद्धतबन्धूनां द्रोहो योऽसाविहोत्थितः कर्मभिर्गृहमेदीयैर्नाहं कल्पो व्यपोहितुं यथा पङ्केन पङ्काम्भः सुरया वासुराकृतं भूतहत्यां तथैवैकां न यज्ञैर्माष्टुमर्हति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे कुन्तीस्तुतिर्युधिष्ठिरानुतापो नाम अष्टमोऽध्यायः। हरे नमः हरे नमः हरे नमः। श्रीकृष्णार्पणमस्तु।